नमो नमः। अहमस्मि डॉक्टर परमेशः, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयतः नवदेहलीतः शिक्षाविभागतः। अद्य पुनरेकवारं भवतीनां च शमेषां हार्दं स्वागतम् अभिनन्दनं करोमि। इदानीम् अजन्तस्त्रीलिङ्गशब्दान् वयम् अधीयानाः स्मः। अजन्तस्त्रीलिङ्गशब्देषु विशिष्य नदीशब्दस्य सुमहान् प्रयोगः भवति। नदीशब्दवदेव कश्चन शब्दः वर्तते गौरीशब्दः, ईकारान्तशब्दः इति। ईकारान्तशब्दः यावन्तः सन्ति तेषां शमेषामपि शब्दानां प्रयोगः समरूपेण भवति। तत्र वयं गौरीशब्दं दृष्ट्वा नदीशब्दं किञ्चित् अवलोकयामः, आगच्छामः तावत्। अत्र नदीशब्दं ज्ञातुं किञ्चित् गौरीशब्दस्य रूपाणि पश्यामः, तद्वदेव भवति। गौरीशब्दात् सु आगच्छति, तस्य लोपः भवति गौरी। गौर्यौ औ आगच्छति, गौर्यौ। नदी शब्दात् औ आगच्छति, नद्यौ। तद्वदेव जस् आगच्छति, नद्यः, गौर्यः इति रूपं यथा भवति तद्वदेव नद्यः इति रूपाणि भवन्ति। हे गौरी, ह्रस्व, अत्र ह्रस्वत्वं जातमस्ति। अम्बार्थनद्यो ह्रस्वः इति सूत्रेण हे गौरी इति रूपं जातम्। अग्रे च हे गौर्यौ इको एणचि इत्यनेन इयणादेशः वर्णव्यत्यासेन वयं पश्यामः। हे गौर्यः इत्यत्रापि तद्वदेव जातमस्ति। हे गौर्यः इत्यत्रापि तद्वदेव रूपं समुत्पन्नमस्ति, हे गौर्यः इति रूपम्। एवमेव अग्रे वयं पश्यामः गौरीम् इति। तो गौरीम् इत्यत्र अम् जातमस्ति, अमि पूर्वा इत्यनेन पूर्वरूप गौरीं, तद्वदेव नदीं। गौर्यौ इत्यत्र औ प्रत्यय इणादेशः गौर्यौ। अत्र पश्यन्तु रूपद्वयं गौर्यौ इत्यत्र दत्तमस्ति। तस्य कारणमस्ति रेफा अस्ति इति कारणेन तस्य परे यः वर्णः अस्ति रेफः, काराभ्यां परस्य यः वर्णः वर्तते तस्य द्वित्वं जातमस्ति। नदीशब्दे तु रेफा नास्ति, तो तत्र द्वित्वस्य प्रसक्तिः नास्ति, सामान्यं भवति, एकमेव रूपं भविष्यति, परन्तु अत्र रूपद्वयमस्ति। तद्वदेव अग्रे वयं पश्यामः गौरीः इति रूपम्। अत्रापि दीर्घः जातः वर्तते, पुनश्च विसर्गः गौरीः। अनन्तरं गौर्या किमपि न जातं, यणादेशः गौर्या, तृतीयायाः एकवचने, तद्वदेव भविष्यति नद्या, किन्तु अत्र विशेषः द्वित्वं जातमस्ति, अतः रूपद्वयं दर्श्यते। नदीभ्यां गौरीभ्यां, तद्वदेव गौरीभिः, भिसागतं, किमपि कार्यं नास्ति। अनन्तरमस्ति गौरी, चतुर्थ्याम् एकवचने किञ्चित् ज्ञेयमस्ति। अत्र गौरीशब्दस्य अस्ति नदीसंज्ञा, यूस्त्राख्यो नदी। तर्हि यूस्त्राख्यो नदी इत्यनेन नदीकार्याणि सर्वाणि भविष्यन्ति। तदा आट् जादीनाम् आट् आगमः भविष्यति। आट् जादीनाम् आट् आगमः वृद्धि च, तदा भविष्यति ऐ, गौरी ऐ। पुनश्च अय आदेशः गौर्यः इति रूपं भविष्यति, गौर्यः। तद्वदेव गौरीभ्यां गौरीभ्यः, गौरी आट् आगमः गशि परे अपि भविष्यति, गौरी अस्, पुनः वृद्धि गौर्यः, अस् विसर्गः गौर्यः। अनन्तरं गौरीभ्यां किमपि नहीं, गौरीभ्यः किमपि कार्यं नास्ति, नदीभ्यः किमपि कार्यं नहीं, तदैव आट् जादीनां नदीकार्यं भविष्यति, आटश्च वृद्धि, तदा नद्यः इति रूपम्। षष्ट्यां किं भविष्यति, गौरी अस्ति, अस्ति, अस् अस्ति, पुनश्च अत्रापि आट् आगमः जातः अस्ति, गौर्याः इति रूपं। गौर्योः ओष् अस्ति, किमपि कार्यं नास्ति, केवलं यणादेशः गौर्यः। गौरीणाम् अत्र किमस्ति, आम् अस्ति, पुनश्च आमि च दीर्घः भविष्यति, गौरीणां दीर्घः अस्त्येव, पुनः च णत्वकार्यं भविष्यति, गौरीणां। सप्तम्यां किमस्ति, अत्रापि नदीकार्याणि भविष्यन्ति, आट् जादीनाम् आट् आगमः भविष्यति, वृद्धिकार्यं भविष्यति, आटश्च आट् आगमः वृद्धि, आट् जादीनां वृद्धिः भवति, पुनश्च गौर्याम् इति रूपं भविष्यति। एवमेव नद्याम् इति रूपं भविष्यति, गौर्योः गौरीषु
एवं अत्र कार्याणि कानि मुख्यरूपेण पञ्चकार्याणि अस्माभिः चिन्तयितुं शक्नुमः। इको एणचि यण भवति, अत्र हरितवर्णीये सर्वत्र यणकार्यमस्ति। अनन्तरमस्ति ह्रस्वः भवति, तत्र सम्बोधने अम्बार्थनद्यो ह्रस्वा इत्यनेन सूत्रेण। अमीपूर्वः इत्यनेन पूर्वरूपं भवति। यथा पश्यन्तु, यत्र यत्र एतादृशमस्ति गौरीम् इत्यत्र पूर्वरूपं जातमस्ति। प्रथमयो पुरुषवर्णदीर्घः इत्यनेन दीर्घः गौरिः इत्यत्र जातः अस्ति। और एतत् पीतवर्णीयं यत्र यत्र अस्ति तत्र युष्टाख्यो नदी इत्यनेन नदीसंज्ञा और नदीसंज्ञककार्याणि अस्माभिः स्मरणीयानि। नदीसंज्ञकानि कार्याणि कानि कानि सन्ति? आटश्च आटागमः, आर्जादीनां वृद्धिः भवति, तदनुपरं यणादेशः भवति। एतत् कार्यम् अस्माभिः अवगन्तव्यमस्ति। तेन वयम् अवश्यं गौरीशब्दवत् नदीशब्दमपि ज्ञातुं शक्नुमः। वाक्यप्रयोगं पश्यामः। गौरी गच्छति, गौर्यौ गच्छतः, गौर्यः गच्छन्ति, गौरी आह्वयतु, गौर्यौ आह्वयतः, गौरीयः आह्वयतः, गौरीं पश्यामि, गौर्यौ पश्यामि, गौरीः पश्यामि, गौर्या साकं भ्रमामि, गौरीभ्यां साकं भ्रमामि, गौरीभिः साकं भ्रमामि, गौर्यै धनं ददामि, गौरीभ्यां धनं ददामि, गौरीभ्यः धनं ददामि, गौरीभ्यः साकं क्रीडामि, गौरीभ्यः धनमानयामि, गौरीभ्यां धनमानयामि, गौरीभ्यः धनमानयामि, गौर्याः भक्तः अस्मि, गौर्योः भक्तः अस्मि, गौरीणां भक्तः अस्मि, गौर्यां गुणः अस्ति, गौर्योः गुणः अस्ति, गौरीषु गुणः अस्ति। एवं कृत्वा वयं सुतरां वाक्यप्रयोगान् कर्तुं शक्नुमः। वाक्यप्रयोगावलेन वयं व्यवहारम् अस्माकं संस्कृतमयं कर्तुं शक्नुमः। संस्कृतमयव्यवहारः यदा अस्माकं समुत्पत्स्यते तदा वयं शनैः शनैः व्याकरणदिशि आत्मनः सन्धानं कर्तुं शक्नुमः। तेन बलेन अस्माकं सुतरां ज्ञानं समुत्पत्स्यते। एवमेव वयम् एतानि एव कार्याणि, पञ्चकार्याणि मनसि निधाय अग्रे अस्माभिः एतत् कार्यं नदीशब्दः अपि द्रष्टुं शक्यते। नदी नद्यौ नद्यः, नदीं नद्यौ नदीः, नद्या नदीभ्यां नदीभिः, नद्यै नदीभ्यां नदीभ्यः, नद्याः नदीभ्यां नदीभ्यः, नद्याः नद्योः नदीनां, नद्यां नद्योः नदीषु। हे नदी, हे नद्यौ, हे नद्यः। पश्यन्तु, अत्र समानानि कार्याणि, गौरीवत् कार्याणि भविष्यन्ति। केवलम् एकमेव कार्यं नास्ति, द्वित्वकार्यं तत्र यद् दृश्यमानमासीत् तद् द्वित्वकार्यं विहाय अन्यानि सर्वाणि कार्याणि भवन्ति। तो नदी अस्ति, नद्यौ स्तः, नद्यः सन्ति, नदीं पश्यामि, नद्यौ पश्यामि, नदीः पश्यामि, नद्या जलेन नद्या क्रीडामि, नदीभ्यां क्रीडामि, नदीभिः क्रीडामि, नद्यै नमामि, नदीभ्यां नमः, नदीभ्यः नमः, नद्याः जलमानयामि, नदीभ्यां जलमानयामि, नदीभ्यः जलमानयामि, नद्यां स्नामि, नद्योः स्नामि, नदीषु स्नामि। हे नदी आशीर्वादान् प्रयच्छतु, हे नद्यौ आशीर्वादान् प्रयच्छतु, हे नद्यः आशीर्वादान् प्रयच्छतु। एवं कृत्वा अत्र व्यवहारः अस्माभिः कर्तुं शक्यते। एवं च अन्यान् अपि एवं भूतान् स्त्रीलिङ्गान्तशब्दान् वयं ज्ञातुं शक्नुमः। यथा कूपी शब्दः कश्चन वर्तते। कूपी कूप्यौ कूप्यः, कूपीं कूप्यौ कूपीः, कूप्या कूपीभ्यां कूपीभिः, कूप्यै कूपीभ्यां कूपीभ्यः, कूप्याः कूपीभ्यां कूपीभ्यः, कूप्यः कूप्योः कूपीनां, कूप्यां कूप्योः कूपीषु। हे कूपी, हे कूप्यौ, हे कूप्यः। तो ईकारान्तः यावन्तः शब्दाः दृश्यमानाः जगति वर्तन्ते तेषां शमेषां स्त्रीलिङ्ग ईकारान्तशब्दानां बाहुल्येन प्रयोगः गौरीशब्दवत् नदीशब्दवत् भवति। यथा एकः शब्दः वर्तते लेखनी, तो लेखनी शब्दस्य अपि तद्वदेव प्रयोगः भवितुम् अर्हति। लेखनी लेखन्यौ लेखन्यः, लेखनीं लेखन्यौ लेखनीः, लेखन्या लेखनीभ्यां लेखनीभिः, लेखन्यै लेखनीभ्यां लेखनीभ्यः, लेखन्याः लेखनीभ्यां लेखनीभ्यः, लेखन्यः लेखन्यौ लेखनीनां, लेखन्यां लेखन्योः लेखनीषु। हे लेखनी,
हे लेखन्यौ हे लेखन्यः। एवं भूताः ईकारान्तः एकेऽपि शब्दाः सन्ति अस्मद्बालाः तेषां प्रयोगबलेन आत्मनः दार्ढ्यं समुत्पादयितुं शक्नुवन्ति। समाजे कथं तेषां व्यवहारः समुत्पद्येत इति ते आनेतुं शक्नुवन्ति। अतः ईकारान्तशब्दस्य प्रतिपदम् अस्माकं ज्ञानम् अनिवार्यमस्ति। तेन बलेन वयं संस्कृतदिशि आत्मनः समर्पणं वर्धनं प्रेरणं च कर्तुं शक्नुमः। तेन च संस्कृतम् अस्मद्मुखे समुपलसति इत्येव उक्त्वा भवतः सर्वान् प्रणम्य धन्यवादान् वितनोमि। धन्यवादः, नमो नमः। पुनः मेलिष्यामः नूतनविषयेण साकं। नमस्कारः।